ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಎರಡನೇ ಶ್ರಾವಣ ಶುಕ್ರವಾರ. ಈ ಶುಕ್ರವಾರ ತುಂಬಾ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳ್ತಿರೋದಂದ್ರೆ, ಇವತ್ತು ಶ್ರಾವಣ ಶುಕ್ರವಾರದ ದಿನ ದೇವಿಯರ ಪ್ರಿಯತಿಥಿಯಾದ ಅಷ್ಟಮಿ ತಿಥಿ ಬಂದಿದೆ. ಜೊತೆಗೆ ಎರಡು ಶುಭಯೋಗಗಳಾದ ಸಾಧ್ಯಯೋಗ ಹಾಗೂ ಶುಭಯೋಗಗಳು ಕೂಡ ಇವತ್ತಿನ ದಿನವೇ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ಲಕ್ಷ್ಮೀಸ್ತವ ಸ್ತೋತ್ರವನ್ನು ಕೇಳುವ. ಈ ಸ್ತೋತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಸಿಗುವ ಫಲಗಳನ್ನು ಮಾತಿನಲ್ಲಿ ಹೇಳಲು ಸಾಧ್ಯವಿಲ್ಲ. ಆದರೆ ಕೆಲವು ಫಲಗಳನ್ನು ಹೇಳುವುದಾದರೆ, ಈ ಸ್ತೋತ್ರವನ್ನು ಇವತ್ತು 11 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ಸಿಗ್ತದೆ. ಆಕಸ್ಮಿಕ ಧನಲಾಭವಾಗ್ತದೆ. ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ. ಶ್ರಾವಣ ಮಾಸವಿಡೀ ಹಣದ ಸಮಸ್ಯೆ ಕಾಡುವುದಿಲ್ಲ. ವಿವಾಹ ಹಾಗೂ ಸಂತಾನದ ಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ. ಪರಮೈಶ್ವರ್ಯ ದೊರೆಯುತ್ತದೆ. ಸೈಟು ಖರೀದಿಸುವಷ್ಟು ಧನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಬಡತನ ಅನ್ನುವುದು ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ. ದುಃಖ ನಾಶವಾಗುತ್ತದೆ. ಸಂತಾಪ ಅಂದರೆ ಕಷ್ಟ ಪರಿಹಾರವಾಗುತ್ತದೆ. ವೈವಾಹಿಕ ಜೀವನ ಸುಖಮಯವಾಗಿರುತ್ತದೆ. ಸಮಾಜದಲ್ಲಿ ಉತ್ತಮ ಪ್ರತಿಷ್ಠೆ ದೊರೆಯುತ್ತದೆ. ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಸಾಲದ ಬಾಧೆ ದೂರವಾಗುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವವರಿಗೆ ಎಲ್ಲ ದುಃಖಗಳಿಂದ ಶಾಶ್ವತವಾಗಿ ಮುಕ್ತಿ ದೊರೆಯುತ್ತದೆ, ಅಂದರೆ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಎಂದು. ಈ ಸ್ತೋತ್ರವನ್ನು ಸರ್ವದೇವರು ಬರೆದಿರುವುದು. ಈ ಫಲಗಳು ನಿಮಗೆ ಶಾಶ್ವತವಾಗಿ ಸಿಗಬೇಕೆಂದರೆ ಇವತ್ತು ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಜೊತೆ ಶ್ರೀ ಗಣೇಶ ದೇವರ ಪೂಜೆಯನ್ನು ಮಲ್ಲಿಗೆಯ ಹೂವನ್ನು ಇಟ್ಟು ಮಾಡಿ ಮತ್ತು ನೈವೇದ್ಯಕ್ಕೆ ಗೋಧಿ ಪಾಯಸವನ್ನು ಅರ್ಪಿಸಿ. ಗಣೇಶ ದೇವರಿಗೆ 21 ಗರಿಕೆ ಹುಲ್ಲನ್ನು ಕೂಡ ಇಡಿ ಮತ್ತು ನೈವೇದ್ಯಕ್ಕೆ ಗೋಧಿ ಪಾಯಸದ ಜೊತೆ ರವೆ ಲಡ್ಡುವನ್ನು ಕೂಡ ಅರ್ಪಿಸಿ. ಹಾಗೂ ಪ್ರತಿ ಶುಕ್ರವಾರ ಈ ಮಂತ್ರವನ್ನು ತಪ್ಪದೆ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಜನ್ಮದ ಸಮಯದಲ್ಲಿ ಗುರು ತುಳಸೀದಾಸರಿಗೆ ಎಷ್ಟು ಹಲ್ಲುಗಳಿದ್ದವು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಡಿ 32. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಉಷಾ ಸಬೀನ್ ಕಟ್ಟಿ. ಉಷಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ವರಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯು ಯಾವ ಬಣ್ಣದ ಸೀರೆಯನ್ನು ಹೆಚ್ಚಾಗಿ ಉಡುತ್ತಾರೆ? ಎ ಕೆಂಪು, ಬಿ ಕಂದು, ಸಿ ಕೇಸರಿ, ಡಿ ನೀಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀಲಕ್ಷ್ಮೀಸ್ತವ ಸ್ತೋತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ನಿಮಗೆ ಏನೇ ತೊಂದರೆ ಇದ್ದರೂ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಜ್ಯೋತಿಷ್ಯಾಲಯದ ಶ್ರೀ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯ ಗುರುಗಳನ್ನು ಸಂಪರ್ಕಿಸಿ. ಗುರುಗಳಿಗೆ ಜ್ಯೋತಿಷ್ಯ ಪರಂಪರೆಯ ಹಿನ್ನೆಲೆ ಇದೆ ಮತ್ತು ಅವರು ನಿಮ್ಮ ಸಮಸ್ಯೆಗಳಿಗೆ ದೈವೀಯ ಪರಿಹಾರವನ್ನು ತಿಳಿಸಿಕೊಡುತ್ತಾರೆ. ಸ್ಕ್ರೀನ್ ಮೇಲೆ ಕಾಣಿಸುತ್ತಿರುವ ನಂಬರ್ ಮೂಲಕ ಗುರುಗಳನ್ನು ಸಂಪರ್ಕಿಸಬಹುದು. ಕ್ಷಮಸ್ವ ಭಗವತ್ಯಂಬಾ ಕ್ಷಮಾಶೀಲೆ ಪರಾತ್ಪರೆ ಶುದ್ಧ ಸತ್ವಸ್ವರೂಪೇ ಚ ಕೋಪಾದಿ ಪರಿವರ್ಜಿತೆ ಉಪಮೇ ಸರ್ವಸಾಧ್ವೀನಾಂ ದೇವೀನಾಂ ದೇವಪೂಜಿತೆ ತ್ವಯಾ ವಿನಾ ಜಗತ್ಸರ್ವಂ ಮೃತ್ಯುತುಲ್ಯಂ ನಿಷ್ಫಲಂ ಸರ್ವಸಂಪತ್ಸ್ವರೂಪಾ ತ್ವಂ ಸರ್ವೇಷಾಂ ಸರ್ವರೂಪಿಣಿ ರಾಸೇಶ್ವರ್ಯದಿ ದೇವಿ ತ್ವಂ ತ್ವತ್ಕಲಾ ಸರ್ವಯೋಷಿತಃ ಕೈಲಾಸೇ ಪಾರ್ವತಿ ತ್ವಂ ಚ ಕ್ಷೀರೋದೇ ಸಿಂಧುಕನ್ಯಕಾ ಸ್ವರ್ಗೇ ಚ ಸ್ವರ್ಗಲಕ್ಷ್ಮೀಸ್ತ್ವಂ ಮರ್ತ್ಯಲಕ್ಷ್ಮೀಶ್ಚ ಭೂತಲೇ ವೈಕುಂಠೇ ಚ ಮಹಾಲಕ್ಷ್ಮೀ ದೇವದೇವಿ ಸರಸ್ವತಿ ಗಂಗಾ ಚ ತುಳಸೀ ಚ ತ್ವಂ ಸಾವಿತ್ರೀ ಬ್ರಹ್ಮಲೋಕತಃ ಕೃಷ್ಣಾ ಪ್ರಾಣಾದಿದೇವಿ ತ್ವಂ ಗೋಲೋಕೇ ರಾಧಿಕಾ ಸ್ವಯಂ ರಾಸೇ ರಾಸೇಶ್ವರೀ ತ್ವಂ ಚ ವೃಂದಾವನವನೇ ವನೇ ಕೃಷ್ಣಪ್ರಿಯಾ ತ್ವಂ ಭಾಂಡೀರೇ. चन्द्रा चादन्दकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वाधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यदि देवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बे काननेऽपि च राजलक्ष्मी राजगेहे ग्रहलक्ष्मीर्ग्रहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वाधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यदि देवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे ग्रहलक्ष्मीर्ग्रहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चादन्दकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे ग्रहलक्ष्मीर्ग्रहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यदि देवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती। गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं। सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यदि देवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती। गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चादन्दकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती। गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं। सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यधिदेवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती। गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं। सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृत्युतुल्यं निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यधिदेवि त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती। गङ्गा च तुलसी च त्वं सावित्री ब्रह्मलोकतः। कृष्णा प्राणादिदेवि त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा च दन्दकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बे काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवता सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्मतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं। सुशीलां सुन्दरी रम्यामतिसुप्रियावादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं। भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शश्वधर्ममोक्षसुहृत्प्रदम्।